ीमा नैव ते मृणाली लौक्रीणाम् लबुजलतानां च तसृणाम् चतुर्भे सौन्दर्यम् सन्तस् यामः कथम् मे कयासिद्धा हस्ते नडिते अमो देव शोचौ अमृत समानि युतृपो न सन्देहस्पन्दो न कतिपताके मनसि नः पिबन्तौ तौ यस्मात् अधिवधो सङ्गरसिकौ कुमारावद्यापे हत्यम्बस्तम्बे रमदनुज कुम्भ प्रकृतिभिः समारब्धा मुक्ता मलिभिरमलाम् आरतिका कुशा भो गो बिम्बा धररुचिभिरन्त शबरिता प्रतापव्यामिश्रा उरतमयितुः कीर्तिमिव ते तव स्तन्यम् मन्ये धरणिधर कन्ये हृदयतः मया पारावारः परिवारे सारस्वतमिव दयावत्या दत्तम् द्रविडशिशुरा स्वाद्यतवयत् कवीनाम् प्रौढानाम् अजनि कमनीय कवयिता र क्रोधज्वाला वरिभिरवरीडेन वपुषा गभीरे तेनाभि सरसि कृत सङ्गो मनसि जः समुत्तस्तौ तस्मात् अचलतनये धूमलतिका जनस्ताञ्जानीरे प्रवचननिरोमावलिरिति कलशयोरन्तरगतम् हनोभूतम् व्योमा प्रविशदि वनाभिङ्कुहरिणीम् स्थिरो गङ्गा